अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। अद्य अत्यन्तहर्षस्य अयं विषयः यत् दिल्ली संस्कृत अकादम्याः समायोजिते अस्मिन् संस्कृत नवोन्मेषः इति व्याख्यान श्रृंखलायाम् अस्मन्मध्ये प्रोफेसर सच्चिदानंद मिश्र महोदयः समुपस्थिताः वक्तृरूपेण। सर्वप्रथमं परंपराम् अनुसरन्ते अहम् आह्वयामि श्री मनोज डीम्री महाभागाय यत् सः मंगलाचरणेन अस्य कार्यक्रमस्य आरम्भं कुर्वन्तु। सर्वेभ्यो नमो नमः। गणनात् सरस्वती रविरुद्र बृहस्पति पंचेतांस स्मरे नित्यं वेदवाणीं प्रवर्तये। हरि ओम मा गायत्री पृष्ठुपजागत्यानुष्टोपङ्क्त्या सह बृहत्तुषणीयः काकुपसु जीभिः सम्यन्तुतवा द्विपदाजास्तुतपदा स्त्रीपदाजाखडपदा विछन्दाजासछन्दा सूचीभिः सम्यन्तुतवाः सहस्तोमाः सह छन्दस आवृताः सह प्रमारिकाया सप्तरेभ्यः पूर्वेखां पन्था मनोदृश्याधीरा अन्वाले वीरे रथयो नरशमिन्ना जज्जाग्रतो दूरमुदे तिदेवं ताधुसुप्तश्चाताथे वैति धूरङ्गमन् ज्योतिकां ज्योतिरेकन् तन्मे मनः शिवशङ्कल्पमस्तु चेन्न कर्मा न्यपशो मानेकिण यज्ञे कृणवन्ति विदधे क्षुधीराः जदपूर्वं जक्षमन्ताः प्रजानां तन्मे मनः शिवशङ्कल्पमस्तु। हरिः ओम। धन्यवादाः मनोज जी, आपका बहुत बहुत धन्यवाद। मनोज जी दिल्ली संस्कृत अकादमी के सक्रिय सदस्य हैं। जैसा कि आप सब जानते हैं कि दिल्ली संस्कृत अकादमी इस वर्ष आजादी का अमृत महोत्सव मना रही है और इस उपलक्ष्य में दिल्ली संस्कृत अकादमी के द्वारा संस्कृत नवोन्मेषः ये एक व्याख्यान श्रृंखला आरंभ की है, जिसमें हम संस्कृत के ऐसे विषय जो कि आज के संदर्भ में भी नित्य नूतन और पूर्ण रूप से उपयोगी हैं, उन विषयों को लेकर हम विद्वानों के व्याख्यान प्रस्तुत कर रहे हैं। और उसी श्रृंखला हमने प्रोफेसर सच्चिदानंद मिश्रा जी का रखा है सबके लिए, विद्वानों के लिए। और ये बड़ा ही रोचक विषय है क्योंकि न्याय व्यवस्था जो प्राचीन काल में आवश्यक थी, आज भी हमारे न्याय दर्शन में जो न्याय व्यवस्था है वो आज के संदर्भ में कितनी उपयोगी है, इस विषय को मैं आपके विषय में कुछ शब्द कहना चाहूंगी। अगर मैं पूरा एक घंटा उसमें कम रहेगा,
परंतु संक्षेप में मैं आपके विषय में ये बता सकती हैं, यानी कि भारतीय दार्शनिक अनुसंधान परिषद, आप मनोनीत मेंबर सेक्रेटरी हैं, और आपकी शिक्षा संपूर्णानंद संस्कृत यूनिवर्सिटी वाराणसी से हुई है। आपने विद्या वारिधि और 3 विषयों में आपने आचार्य किया है। एक में भी करना कठिन हो जाता है, और आपने 3 विषयों में नव्य न्याय और साहित्य, ये तीनों ही ज्ञान मुझे लगता है कि अधूरा ही रह जाता है, शायद संभव सिद्धि प्राप्त की है। और न केवल आपने आचार्य ही किया है, अपितु अभी भी आप इन्हीं विषयों पर और भी कार्य कर रहे हैं। इनके साथ साथ आप धर्म और दर्शन पर और भी अधिक आगे, और मनोविज्ञान पर आपकी रुचि है और आप इस पर कार्य कर रहे हैं। आप और बौद्ध दर्शन पर भी आजकल आप कार्यरत हैं। और आप 25 वर्ष से प्रोफेसर के रूप में का BHU में आपने काम किया, राष्ट्रीय संस्कृत संस्थान पुरी में आपने कार्य किया, और आप 6 महीने से आप यहाँ पर ICPR के मनोनीत सचिव सदस्य के रूप में कार्य कर रहे हैं। आपने 10 शोध छात्रों को शोध कार्य करवाया। आपकी 10 पुस्तकें जो कि आपने स्वयं आपके द्वारा रचित हैं, प्रकाशित हैं, और इसके अतिरिक्त आपने पुस्तकों में अपने चैप्टर्स भी लिखे हैं, अपने जर्नल्स में ढेरों आपके आर्टिकल्स हैं, रिसर्च पेपर्स हैं, आपके लेक्चर, बहुत सारे लेक्चर्स हैं। और हम बहुत ही भाग्यशाली हैं कि आज आप हमारे बीच में इस विषय को लेकर कि जो न्याय व्यवस्था, आज की न्याय व्यवस्था में न्याय दर्शन की उपयोगिता क्या है। क्योंकि हम जानते हैं कि प्राचीन जो हमारी पद्धति थी वो राजाओं का समय था, और जो भी व्यवस्था थी न्याय व्यवस्था, वो राजा स्वयं ही देखते थे। परंतु आज जो परिस्थिति है उसमें न्याय व्यवस्था देखने वाले एक अलग ही जो है दल है, जो कि न्याय व्यवस्था देखता है। तो ये जिज्ञासा बनती है कि प्राचीन न्याय व्यवस्था किस प्रकार से आज की इस न्याय व्यवस्था को उपयोग दे सकती है, उसके लिए उपयोगी सिद्ध हो सकती है। क्योंकि जब हम कालिदास पढ़ते हैं, जब हम वैदिक साहित्य पढ़ते हैं, जब वेदों को देखते हैं, तो वेदों में जिस प्रकार से उस समय महिलाओं की किस प्रकार से वो उनका सशक्तिकरण था, और आज महिलाओं की स्थिति यद्यपि धीरे धीरे वो बढ़ती जा रही है, अच्छी होती जा रही है, परंतु यदि हम उससे तुलना करें और हम उससे आज किस प्रकार से हम उनसे सीख कर, उस प्रणाली से सीख कर किस तरह से अपनी न्याय व्यवस्था को सुदृढ़ बना सकते हैं, इस विषय को लेकर आज आप हमारे बीच में हमें ज्ञान संपन्न करेंगे, हमारे ज्ञान को बढ़ाएंगे। तो मैं सभी दिल्ली संस्कृत अकादमी सदस्यों सहित हमारे बीच में बलदेवानंद सागर जी भी हैं, हमारे कार्यकारिणी के सदस्य हैं, हमारे बीच क्षेमचंद जी हैं, उसके बाद हमारे अकादमी के सब सदस्य हैं, और भी जितने भी दर्शक हैं जो आपके इस व्याख्यान को सुन देख रहे हैं। आज का व्याख्यान आपका उन सबको लाभान्वित करेगा। इसी के साथ मैं आपको आमंत्रित करती हूँ कि आप अपने विद्वत्तापूर्ण व्याख्यान से हम सबको संबोधित करें। आपका स्वागत है। नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः। Respected and honorable members of the Delhi Sanskrit Academy, सम्माननीयाः देहली संस्कृत अकादम्याः सदस्याः, सम्माननीयाः श्रोतारः, इदम् अस्माकं सौभाग्यं यत् वयमत्र आहूताः भवद्भिः अस्मिन् कार्यक्रमे किमपि वक्तुं तद् वैदुष्यपूर्णं भविष्यति न वा इति न जानामि, परन्तु यत्किञ्चिदपि मह्यं प्रतिभाति तत् इदानीं प्रतिपादयितुं
अहमिहे। विषयः गृहीतो वर्तते आधुनिक न्याय प्रणाल्यां न्याय अष्टादश विद्यास्थानेषु अन्यतमं विद्यास्थानं भवति इति प्रसिद्धमस्ति। संस्थाय विस्तरः इति क्रमेण न्यायशास्त्रस्य 18 विद्यास्थानेषु परिगणनं विद्यते। श्रूयते तावत् इदम् आभाणकं काणादं पाणिनीयं च सर्वशास्त्रोपकारकम्। तत्र काणादपणं पदं वस्तुतः न्यायशास्त्रस्य वैशेषिकशास्त्रस्य च द्वयोः प्रतिपादकं भवति। तथा च न्यायशास्त्रं सर्वशास्त्रोपकारकं भवति इति विद्यते प्रसिद्धि। अत्र नास्ति कश्चन संशीतिलेशोऽपि यत् न्यायशास्त्रं सर्वशास्त्रोपकारकं विद्यते। सर्वशास्त्रोपकारकं नाम न्यायशास्त्रं साहित्यमपि उपकरोति, अन्यानि दर्शनान्यपि उपकरोति, व्याकरणमपि उपकरोति, तथा च विचारस्य सर्वाः पद्धतिरुपकरोति। परन्तु इदं न्यायशास्त्रम् एकं दर्शनं भवति। दर्शनत्वेपि न्यायशास्त्रस्य एका प्रतिपादनशैली विद्यते, एकः प्रविधिः विद्यते। तत्र विचारणीयं तावत् इदमेव यत् अस्य न्यायशास्त्रस्य आधुनिक न्याय प्रक्रियायां कश्चन उपयोगः भवितुमर्हति न वा। न्याय प्रक्रियायां न्यायशास्त्रस्य कश्चन उपयोगः अत्र विद्यते कश्चन अवरः। यतो हि मीमांसायाम् अनेकानि विधिवाक्यानि सन्ति। तेषां विधिवाक्यानाम् अवगमाय व्याख्यानाय मीमांसकैः काचन निर्णयपद्धतिः आविष्कृता विद्यते। तदुच्यते यत् तत्र कश्चन मार्गः अस्ति, काचन रीतिः अस्ति, अर्थनिर्धारणस्य केचन उपायाः तत्र परिगणिताः सन्ति। तान् उपायान् आधारीकृत्य मीमांसाशास्त्रस्य मार्कण्डेय काटलु प्रभृतिभिः अनेकैः न्यायाधीशैः उपयोगः विहितः विद्यते। परन्तु न्यायशास्त्रस्य आधुनिक न्याय प्रक्रियायां कश्चन उपयोगः भवितुमर्हति न वा इति विषये काचन चर्चा तावत् इदानीं कालं यावत् सम्यक्तया नैव प्रचलति। परन्तु न्यायशास्त्रस्य आधुनिक न्याय प्रक्रियायां महान् उपयोगः भवितुमर्हति। तत्र कौटिल्ये अर्थशास्त्रे कौटिल्येन एवं प्रोक्तमस्ति, प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणां शाश्वतान्वीक्षिकीमता। तथा च प्रदीपः सर्वविद्यानाम्, इदं न्यायशास्त्रं सर्वविद्यानां प्रदीपत्वेन तत्र परिगणितं विद्यते। उपायः सर्वकर्मणां, सर्वेषां कर्मणाम् इदं न्यायशास्त्रम् उपायभूतम्। अथ च आश्रयः सर्वधर्माणां, सर्वेषां धर्माणाम् आश्रयभूतम् इदं न्यायशास्त्रं विद्यते इत्यपि तत्र प्रतिपादनं कौटिल्ये अर्थशास्त्रे विद्यते। यद्येवमस्ति तर्हि न्यायशास्त्रस्य तत्रापि कश्चन उपयोगः स्यात् इति प्रतीयते। कथम् उपयोगः? न्यायशास्त्रे
शास्त्र इदानीं तावत् नव्यन्यस्ति न वदामि, तस्तु अस्य उपयोगी प्रति तत्र शास्त्रे ज्ञानान्यश्रेयसाधिगमः इति रीत्या तेषां षोडशतत्त्वानां परिगणनं न्यायशास्त्रस्य प्रथमे सूत्रे कृतं विद्यते। तत्रापि एतेषु षोडशतत्त्वेषु संशयादारभ्य निर्णयपर्यन्तानि तत्त्वानि परिगणितानि सन्ति। तेषां तत्त्वानां स्वयं कथं निर्णयप्राप्तौ उपयोगः कर्तुं शक्यते, अत्र तस्य प्रयोजनम्। तथा च कथंकारं कश्चन निर्णयः प्राप्तव्यः, कथं तावत् किमपि निर्णयम्। यतो हि किं भवति पश्यतु, एकम् उदाहरणमादाय विद्यालये प्रस्तुतः तस्य तेन चौर्यं कृतमस्ति इति विद्यते आरोपः। तेन कस्यचन हिंसा विहिता अस्ति इति विधानं स्वीकृते, यत् यावत् निरपराधः स्वीक्रियते, तर्हि कार्यालयेषु न्यायालयेषु का व्यवस्था विद्यते? व्यवस्था एतादृशी अस्ति यत् यदि कश्चन जनः तत्र विद्यते तर्हि सः जनः तत्र प्रस्तुतः पक्षद्वयं भवति। एकः प्रोच्यते वादी, अपरः प्रोच्यते प्रतिवादी। एकस्य लक्ष्यं भवति तं जनम् अपराधिनं साधयितुं प्रयासः। एकः जनः, एकः अधिवक्ता, वकील इति उच्यते हिंदी भाषायां, एडवोकेट इति आंग्ल भाषायां। तर्हि एकः अधिवक्ता, वाक्कीलः इत्यपि कश्चन अनुवादः तत्र विद्यते। तर्हि एकः वाक्कीलः स्वयं अन्यस्य तस्य अपराधिनः आरोपिणः दोषान् साधयितुं प्रयासं विदधति। अन्यस्तु तस्य निरपराधत्वं साधयितुं प्रयासं करोति। तर्हि पक्षप्रतिपक्ष परिग्रहः तत्र भवति। तर्हि सः सोऽयं पक्षप्रतिपक्ष परिग्रहः यदा भवति तदा वस्तुतः संशयः भवति। तर्हि संशयः अस्ति चेत् तर्हि प्रथमम् एवमपि निर्धार्यं यत् सः अपराधी अस्ति न वा इति सोऽयं वाक्कीलोऽपि निर्धारयितुम् इच्छति। अनन्तरं च सः वाक्कीलः तस्य अपराधित्वं साधयितुं प्रवर्तते, अन्यस्तु तस्य निरपराधत्वं साधयितुं प्रवर्तते। तर्हि किं भवति? पक्षप्रतिपक्ष परिग्रहः भवति। तर्हि न्यायशास्त्रम् इदं यदस्ति तस्य आधुनिकन्यायप्रणाल्यां तथा उपयोगः भवितुमर्हति, येन उपयोगेन एषा आधुनिकन्यायप्रणाली या दीर्घकालं यावत् कस्यचन निरपराधित्वसाधनाय सापराधित्वसाधनाय वा अत्यन्तं कालं निर्वहति, तदपेक्षया यदि न्यायशास्त्रप्रणालीं स्वीकृत्य चर्चा प्रवर्तेत तर्हि सः कालः कश्चन न्यूनीकृतः स्यात्। न्यूनीकृते तस्मिन् काले समस्यानां निर्णयः
सारल्येन अल्पेन कालेन कर्तुं शक्यः। यतो हि न्यायशास्त्रे वादस्यापि प्रक्रिया प्रतिपादिता विद्यते। वाद प्रक्रिया का भवति तस्य विषये वाद जल्प वितंडा हेत्वाभास छल जाति निग्रह स्थानानि एतानि सप्त तत्वानि तत्र परिगणितानि सन्ति। यदि विचारयामश्चेत् तर्हि आधुनिक न्याय प्रणाल्यां कदाचित् जानता वा अजानता वा निग्रह स्थानानामपि प्रयोगः भवति, जात्युत्तराणामपि प्रयोगः भवति, कदाचित् तु हेत्वाभासानामपि प्रयोगः भवति। यतो हि यदा कश्चन जनः न्यायालये प्रस्तुतः तर्हि तस्य निरपराधित्वं सापराधित्वं वा इति निर्धारणीयं भवति। तर्हि कथंकारं सापराधित्वं तस्य निर्णयम्, कथंकारं निरपराधित्वं तस्य निर्णयम्। तत्र केवलम् एकमेव प्रमाणं तत्र प्रवर्तते, तत्प्रमाणं भवति अनुमानम्। यतो हि प्रत्यक्षं तत्र न प्रवर्तते, तस्य सापराधित्वं निरपराधित्वं वा साधयितुं प्रत्यक्ष प्रमाणं न प्रवर्तते। यतो हि सः न्यायाधीशः न्यायालये तिष्ठति, यत्र घटना संजाता तस्मिन् स्थले सः नैव आसीत्। पुनश्च यैः रक्षकैः सोऽयं जनः धृतः आनीतश्च तेषां निष्ठापि संदिग्धा भवति। तैः वस्तुतः सः जनः अत्र समाहूतः विद्यते, वस्तुतः तेन जनेन अपराधः कृतः अस्ति न वा इति निर्धारितं नास्ति। तर्हि किं करणीयमस्ति? न्यायालये न्यायाधीशेन एषः निर्णयः करणीयः। तर्हि न्यायाधीशस्य पुरतः वाक्कीलौ तौ अनुमानं प्रयुञ्जतः। तर्हि अनुमानं कश्चन अनुमानम् एकः वाक्कीलः प्रयुङ्क्ते, अपरोऽपि वाक्कीलः अपरम् अनुमानं विरोधानुमानं प्रयुङ्क्ते। तर्हि यदि अनुमानं सम्यक् अस्ति, यदि तस्मिन् अनुमाने दोषाः न सन्ति, तर्हि तस्य अनुमानस्य साधुत्वं भवति। यदि वा तस्माद् अनुमानात् बलवत्तरं प्रमाणं बलवत्तरम् अनुमानम् अन्येन प्रस्तुतं, तर्हि तस्य अनुमानस्य असाधुता भवति। असाधुतायां संजातायां तदनुमानं सम्यक् न स्वीक्रियते, तदनुमानं खण्डितं भवति। अत एव वयं सर्वे जानीमः यत् आधुनिक न्याय प्रणाल्यां तेषाम् अनुमानानां तथा सम्यक्तया प्रवर्तनं न भवति, प्रयोगः न भवति। यतो हि न्यायालयेषु कश्चन पक्षः यदा समुपस्थापितः भवति, तर्हि तत्र दीर्घाणि उत्तराणि दीर्घश्च पक्षः प्रतिपादितः भवति। बहूनि वाक्यानि बहव्यः युक्तयः तत्र प्रस्तुताः भवन्ति, परन्तु कदाचित् तासां युक्तीनां कदाचित् तु तेषां तथ्यानां सम्यक्तया मेलनं न भवति। यतो हि याः युक्तिः भवन्ति, अस्माकं भाषासु याः युक्तिः भवन्ति, ताः युक्तिः सम्यक्तया स्फुटाः न भवन्ति। अस्माकं भाषा वस्तुतः अनेक दोष समन्विता। अतएव भाषायाः यः प्रयोगः भवति, सः प्रयोगः तथा
सम्यक्तया प्रस्तुतः न भवति, स्वकीयं पक्षम अन्यः सम्यक्तया न प्रस्तौति। अतएव यदा प्राचीनां प्रक्रियाम् आधारीकृत्य यस्य विषये एवं प्रोच्यते यत् वादः करणीयः भवति, यस्य विषये गीतायां प्रोक्तमस्ति वादः प्रवदतामहम्। वादः प्रवदतामहं नाम उच्यते तत्त्वबुभुत्सु कथा वादः। वादो नाम तत्त्वबुभुत्सु कथा, तत्त्वं निर्णेतुं या कथा भवति, तत्त्वनिर्णयाय या कथा भवति, या कथा नाम यः वादविवादः भवति, सः वादविवादः कथा वादपदनामधेयः। वादः प्रवदतामहम् इति वदता भगवता श्रीकृष्णेन, अतएव वादस्य सर्वश्रेष्ठं महत्त्वं प्रतिपादितम्। तर्हि वादः कथं भवेत्? अस्य विषये प्राचीन न्यायशास्त्रे अत्यन्तं समीचीनया पद्धत्या विचारः कृतः। तत्र एवं प्रोच्यते प्रमाण तर्क साधनोपालम्बः पक्ष प्रतिपक्ष परिग्रहः पंचरूपोपपन्नः वादः। प्रमाण तर्क साधनोपालम्बः, यस्मिन् वादे प्रमाणेन तर्केण च साधनम् उपालम्भश्च क्रियते। प्रमाणेन साधनं क्रियते, उपालम्भोऽपि क्रियते। तर्केण साधनं न क्रियते, तर्केण केवलं निराकरणं क्रियते। प्रमाण तर्क साधनोपालम्बः पक्ष प्रतिपक्ष परिग्रह। तत्र पक्ष प्रतिपक्ष परिग्रहोऽपि भवितुमर्हति। पक्ष प्रतिपक्षः स्यात्। एकः वदति अयम् अपराधी, अन्यः वदति अयं नापराधी। तर्हि कथम् एतत् साधनीयं यत् अयम् अपराधी? तत्र वस्तुतः किं भवति, अनेकानि अनुमानानि प्रस्तुतानि भवन्ति। एकम् अनुमानं किमपि साधयितुं, तत् साधयितुम् अपरम् अनुमानं भवति, तत् साधयितुं किमपि अन्यद् अनुमानं भवति। तर्हि तत्र यानि अनुमानानि प्रयुक्तानि भवन्ति, तेषु अनुमानेषु कस्य अनुमानस्य साधुत्वं, कस्य अनुमानस्य असाधुत्वम् इत्यपि विवेचनीयम्। एतद् विवेचनाय तत्र चर्चा विद्यते हेत्वाभासानां। हेत्वाभासस्य निरूपणं कृतमस्ति। तर्हि हेत्वाभासाः तत्र निरूपिताः सन्ति। वस्तुतः तर्कशास्त्रं प्राचीनं तर्कशास्त्रं पाश्चात्यं तर्कशास्त्रम् अपि विद्यते, परन्तु पाश्चात्यं तर्कशास्त्रं वस्तुतः आकारिकं तर्कशास्त्रम्। तत्र आकारिकं तर्कशास्त्रं नाम तत्र उच्यते फॉर्मल लॉजिक। तत् पाश्चात्यं तर्कशास्त्रम् आकारं चिन्तयति, आकारदृष्ट्या तत्र तथ्यानाम् आलोचनं करोति। तत्र तथ्यानि यानि सन्ति तानि तथ्यानि स्वीकृत्य कथम् अनुमान प्रयोगः कर्तव्यः, अस्य विषये तत्र तथा प्रयोगः। तत्र प्राचीन न्यायशास्त्रं यदस्ति तन्न्यायशास्त्रम् अनुमान प्रयोग द्वारा, अनुमान प्रयोगः भवति वादेषु पूर्वपक्षिणा प्रतिपक्षिणा च, वादिना प्रतिवादिना च। तर्हि वाद प्रतिवादिनौ यदा अनुमान प्रयोगं कुरुतः तदा अनुमान प्रयोग काले तेषां पक्षाणां तेषां अनुमान प्रयोगानां विवेचनं करणीयम्। तथा च प्रोक्तं पक्ष प्रतिपक्ष परिग्रहः। पक्ष परिग्रहः स्यात्, प्रतिपक्ष परिग्रहः स्यात्। पुनश्च पंचरूपोपपन्नता भी तत्र अपेक्षणीया इत्यपि उच्यते। कथं पंचरूपोपपन्नता?
अर्थात तत्र नैयायिकैः एका प्रक्रिया अत्यन्तं महत्वपूर्णा प्रक्रिया प्रतिपादिता विद्यते यत् पञ्चावयव वाक्यानां प्रयोगः करणीयः। पञ्चावयव वाक्यानि कानि भवन्ति? प्रतिज्ञा भवति, हेतुः भवति, उदाहरणं भवति, उपनयः भवति, निगमनं भवति। प्रतिज्ञा, हेतु, उदाहरण, उपनय, निगमनानि एते पञ्चावयवाः भवन्ति। तर्हि प्रतिज्ञा प्रथम यदा यथा अत्र उदाहरणरूपेण यदि कश्चन जनः तत्र न्यायालये समाहूतः तर्हि तस्य विषये एवं प्रतिपादनीयं। प्रथम अनुमानं प्रयोक्तव्यम्, अयम् अपराधी। कथम अपराधी? यतो हि अयं चौर्यकार्यं कृतवान्। तर्हि एतद् अनुमानं सम्यक् भवति, साधु भवति तदानीमेव यदि प्रथमम् इदं सिद्धं यत् अनेन चौर्यं कृतं। तर्हि पुनश्च चौर्यकरणेन अपराधस्य व्याप्तिरस्ति चौर्ये। अर्थात यः कश्चनापि चौरः भवति स चौरः अपराधी भवति। परन्तु पश्यतु, सर्वोऽपि चौरः किम् अपराधी भवति? न भवति। कदाचित् गृहेपि कश्चन चौर्यं कृतवान्, कश्चन बुभुक्षितः अस्ति, सः बुभुक्षितः चौर्यं कृतवान्। तर्हि बुभुक्षितः यदि सोदर पूरणार्थं चौर्यं कृतवान् तर्हि तस्य इदं चौर्यकार्यं वस्तुतः अपराधकार्यं न भवति। कुतः तत्र अपराधकार्यं तद् न भवति? यतो हि तस्य इदं यत् चौर्यम् अस्ति तत् चौर्यम् अपराधकार्यं न भवति। पुनश्च पश्यतु, केनचित् कस्यचित् प्राणहननं कृतं, प्राणानि कस्यचन हिंसा कृता, परन्तु हिंसा कृता अस्त्यपि, यद्यपि हिंसा अस्ति परन्तु सा सर्वापि हिंसा दण्डनीया न भवति। सर्वयापि हिंसया कश्चन अपराधी न भवति। कया हिंसया अपराधी भवति? यथा कश्चन नरः, कश्चन सैनिकः देशस्य सीमा प्रान्ते तिष्ठन् पर राष्ट्रस्य सैनिकान् हन्ति, परन्तु परराष्ट्रस्य सैनिकान् घ्नतः तस्य अपराधित्वं न भवति। कदा अपराधित्वं भवति? यदा स्वकीये राष्ट्रे सः कश्चन हन्ति। अतएव एतत् सर्वं यदा अनुमानाकार रूपेण प्रतिपाद्यते तदा एतत् सर्वं सुस्पष्टतया पुरस्तात् समायाति। नव्यनैयायिकानामपि वस्तुतः एषा शैली विद्यते यत् किमपि यत् प्रतिपादनीयमस्ति तत् सर्वमपि युक्तिपुरस्सरं प्रतिपादनीयम्। युक्तिरहितं किमपि नैव प्रतिपादनीयम्। पुनश्च यदपि प्रतिपादनीयं तत् स्पष्टतया सरलतया प्रतिपादनीयं। सुस्पष्टता तत्र अपेक्षिता भवति। सुस्पष्टता नास्ति चेत् तर्हि नैयायिकवचनं तन्न भवति। तर्हि नैयायिकानाम् एषा रीतिः यत् अनुमानस्य यः प्रयोगः कृतः सः सर्वोऽपि अनुमानप्रयोगः युक्तिरीत्या प्रस्तोतव्यः। युक्तिम् आधारीकृत्य तत्र सोऽयं हेतु व्यभिचारी न भवेत्। अतएव यथा अनुमान प्रयोगः क्रियते तर्हि वस्तुतः किं महत्वपूर्णं भवति? इदानीं यदा कश्चन गच्छति न्यायालयं प्रति तर्हि न्यायालये गते स्वकीयस्य पक्षस्य प्रतिपादनं यदा वाक्कीलमाध्यमेन क्रियते तर्हि बहूनि तथ्यानि तत्र प्रतिपादितानि भवन्ति। एतद् बृहत् एतावान् महान् भवति तत्र फाइल् महान् भवति, महती
संपत्तिः भवति कर्गजानां। तर्हि एतेषां समेषां कर्गजानां प्रस्तुतिः यदा तत्र क्रियते तर्हि किं महत्त्वपूर्णमस्ति, किं वा त्याज्यमस्ति, किं वा तत् तथा महत्त्वपूर्णं नास्ति, एतत् सर्वं तया रीत्या समुपस्थितं न भवति न्यायप्रणालीम् आधारीकृत्य। यतोहि तत्र अनुमानानि प्रयोक्तव्यानि भवन्ति। अनुमानं यदा प्रयोक्तव्यं, किमपि अनुमानं गृह्णातु, नैयायिकाः सम्यक्तया केवलं पञ्चवाक्यप्रयोगेनैव सर्वमपि अनुमानजातं प्रयोक्तुं शक्नुवन्ति। प्रतिज्ञा, हेतुः, उदाहरणम्, उपनयः, निगमनं च। तर्हि यदा एवं प्रतिपाद्यते तत्र प्रतिज्ञावाक्यं कृतं, प्रतिज्ञावाक्यं प्रथमं प्रयुक्तं, हेतुवाक्यं प्रयुक्तं, उदाहरणवाक्यानि तत्र प्रयुक्तानि, तत्र एतत् सर्वमपि उदाहरणवाक्यमपि तत्र प्रयोक्तव्यं भवति। परन्तु वस्तुतः तत्र सौन्दर्यं कुत्र विद्यते, कथं तावत् न्यायशास्त्रस्य उपयोगः भवितुमर्हति इति मया पक्षः स्वीकृतः। वस्तुतः न्यायशास्त्रस्य उपयोगः तया रीत्या भवितुमर्हति यया रीत्या नैयायिकाः स्वपक्षस्थापनं कुर्वन्ति। यदि नैयायिकानां रीत्या स्वपक्षस्थापनं भवति, परपक्षखण्डनं च भवति, तदा युक्तयः सुस्पष्टतया पुरस्ताद् आगमिष्यन्ति। तदनुमानं सम्यक् अस्ति न वा इति विवेचने अत्यन्तं मतभेदः न भविष्यति। पुनश्च युक्तयः सम्यक्तया पुरस्ताद् आगताः भविष्यन्ति। तासु एव युक्तिषु, तेष्वेव अनुमानेषु तर्काणामपि कश्चन उपयोगः भवितुमर्हति, तर्काणामपि प्रयोगः भवितुमर्हति। तर्काः यदा प्रयुक्ताः तर्हि तैः तर्कैः स्वपक्षस्थापनं, स्वपक्षसमर्थनं। कथं स्वपक्षसमर्थनं? परपक्षनिराकरणद्वारा। तर्कस्य माहात्म्यम् इदमेव यत् तर्केण वस्तुतः स्वपक्षसाधनं न क्रियते, किन्तु तर्केण केवलं परपक्षनिराकरणं क्रियते। अनुमानं यद् भवति तेन तु स्वपक्षसाधनं। यथा यद्यत्र यदि धूमो वह्निव्यभिचारी स्यात् तर्हि वह्निजन्यो न स्यात् इति रीत्या कश्चन तर्कप्रयोगः क्रियते। यदि तथैव रीत्या तर्कप्रयोगः कर्तुं शक्यते अपराधस्थलेपि। यदि अयं चौरः स्यात् तर्हि तस्मिन् गृहे अवश्यमेव गतः स्यात् यस्मिन् गृहे चौर्यकार्यं जातम्। तस्मिन् गृहे अयं न गतः तर्हि अनेन कथं चौर्यकार्यं कृतम् इति सम्यक्तया तत् स्पष्टीकर्तुं शक्यते। तर्हि तर्कस्यापि प्रयोगः कर्तुं शक्यते। अर्थात् किं भवति, नैयायिकानां या अनुमान प्रक्रिया, यतोहि न्यायशास्त्रं किं भवति, न्यायशास्त्रस्य नामान्तरं भवति आन्वीक्षिकी। आन्वीक्षिकी, आन्वीक्षिकी नाम अनुपश्चाद् ईक्षणम्, अन्वीक्षणं, सैव अन्वीक्षा। तया प्रवर्तमानं शास्त्रम् आन्वीक्षिकी, न्यायविद्या न्यायशास्त्रम्। तर्हि अन्वीक्षया प्रवर्तमानं यत् शास्त्रं तच्छास्त्रम् एव आन्वीक्षिकी इति प्रोच्यते। अर्थात् अस्मिन् शास्त्रे अनुमानस्य माहात्म्यं विद्यते। सदनुमान प्रयोगः कथं करणीयः अस्मिन् विषये अत्र चर्चा कृता। अत्र न्यायशास्त्रस्य आधुनिक न्याय प्रक्रियायाम् अस्मादेव कारणात् उपयोगः भवितुमर्हति यत् तत्रापि वस्तुतः अनुमानानामेव प्रयोगः करणीयः। परन्तु अत एव किं भवति, भवन्तः सर्वे जानन्ति कश्चन वाक्कीलः श्रेष्ठः उच्यते, कश्चन तु तथा श्रेष्ठः न प्रोच्यते। किं कारणं तत्र? कारणम् इदमेव यत् सोऽयं वाक्कीलः श्रेष्ठः स्वीकृतः भवति यः अनुमानं प्रयोक्तुं सम्यक्तया जानाति, जानाति कया रीत्या स्वपक्षः स्थापनीयः।
स्वपक्षः कया रीत्या स्थापनीयः येन सः न्यायाधीशः मत्पक्षमेव सत्यं स्वीकृत्य निर्णयं दास्यति। अतएव एतद् यद् भवति तस्य प्रयोजनम् इदमेव, यत् अनुमानं तत्र तथा प्रयोक्तव्यं येन अनुमानेन तस्य अनुमानस्य सदनुमानता। वस्तुतस्तु सर्वाण्यपि अनुमानानि सदनुमानानि न भवन्ति, कदाचित् तु असदनुमानान्यपि प्रयुक्तानि भवन्ति। वयं जानीमः कदाचित् यदा कश्चन वाक्कीलः तथा समर्थः न भवति तदा सः सदनुमानं नैव प्रयुङ्क्ते, असदनुमानं प्रयुङ्क्ते। असदनुमाने प्रयुक्ते तेनापि अतएव वाक्कीलयोः तथा यदा कश्चन शक्तिशाली भवति, समर्थः भवति, महान् धनसम्पन्नः भवति, समृद्धः भवति, तदा सः चिन्तयति तादृशः वाक्कीलः चेतव्यः यः समर्थः स्यात्, यः सम्यक्तया मत्पक्षं समुपस्थापयिष्यति। तर्हि यदि अनुमान प्रयोगे चातुर्यमस्ति, अनुमान प्रयोगे यदि कौशलमस्ति, तदा तस्य अनुमान प्रयोगस्य सम्यक्ता सारल्येन अवगन्तुं शक्यः। यदि अनुमान प्रयोगे साफल्यं नास्ति, चातुर्यं नास्ति, तदा तस्य अनुमान प्रयोगस्य साफल्यं नैव स्वीकर्तुं शक्यते। तत्र पश्यतु, अनेकत्र जात्युत्तराण्यपि प्रयुक्तानि भवन्ति, न्यायालयेष्वपि जात्युत्तराणि प्रयुक्तानि भवन्ति। इदानीमपि एकम् उदाहरणं प्रदाय वदामि। यथा यदि कश्चन एवं अनुमानं प्रयुक्तं, शब्दः अनित्यः कार्यत्वात् घटवत्, तर्हि शब्दः अनित्यः कार्यत्वात् घटवत् इति रीत्या शब्दः अनित्यः अस्ति। कुतः अनित्यः अस्ति? यतोहि शब्दः कार्यः। पुनश्च घटवत्, घटोपि कार्यः, शब्दोपि कार्यः। अतएव घटवत् शब्दस्य अनित्यता आपन्ना। परन्तु कश्चन अत्र जात्युत्तरं प्रयोक्तुमर्हति। भवान् घटसाधर्म्यात् शब्दस्य अनित्यतां प्रस्तौति। किं घटसाधर्म्यं शब्दे? घटोपि कार्यः, शब्दोपि कार्यः। तर्हि तथैव आकाशसाधर्म्यमपि शब्दे विद्यते। शब्दोपि अमूर्तः, आकाशोपि अमूर्तः। तर्हि यदि घटसाधर्म्यात् शब्दः अनित्यः स्यात्, तर्हि आकाशसाधर्म्यात् शब्दस्य नित्यता कथं न स्यात्? तथैव पश्यतु, इदानीं कदाचित् एतादृशानि अनुमानान्यपि प्रयुक्तानि भवन्ति न्यायालयेषु। अयं जनः अपराधी। कुतः अयं जनः अपराधी? यतोहि अयं मदिरां पिबति, अयं मद्यपः, अयम् अपराधी मद्यपत्वात्। तर्हि अनया रीत्या यदि अनुमानं प्रयुक्तं, तर्हि मद्यपसाधर्म्यात् यदि मद्यपाः अनेके भवन्ति, ये अपराधिनः भवन्ति, अयमपि मद्यपः, अतएव अयमपि अपराधी। एवं कदाचित् अस्माकमपि अनुमानं भवति। सामान्य लोकाः अपि एवमेव कदाचित् चिन्तयन्ति, यदि कश्चन मद्यपः अस्ति तर्हि सः चरित्रहीनः भविष्यति, सः सम्यक् न भविष्यति, सः साधु न भविष्यति। परन्तु पश्यतु, यदि मद्यपत्वात् कस्य अपराधित्वं भवति, कस्यचन असाधुत्वं भवति, तर्हि फ्रांस नगरे, जर्मनी नगरे, स्विट्जरलैंड नगरे, देशे, एतेषु देशेषु सर्वेषामेव अपराधित्वं भवेत्। ते तु जलवत् मद्यं पिबन्ति। तर्हि मद्यपत्वात् कस्यचन अपराधित्वं न भवितुम्। पुनश्च कुतः एतत् निर्धारयितुं शक्यते? यतोहि वस्तुतः अत्र मद्यपत्वं
यद् भवति तद् आधारभूतं न भवति अपराधित्वस्य। कदाचित् मद्यपः सन् कश्चन जनः अपराधी भवितुमर्हति, परन्तु मद्यपत्वात् सर्वस्यापि अपराधित्वं भवति इति तु न वक्तुं शक्यम्। यदि कश्चन स्वल्पमेव मद्यं पिबति तर्हि तस्य अपराधित्वं भविष्यति इति तु न वक्तुं शक्यम्। यदि कश्चन अत्यन्तं मद्यं पिबति तर्हि तस्य अपराधित्वं भवितुमपि अर्हति, यतोहि सः यदा मदमत्तः भवति, मद्यप्रभावे समागतः भवति, तर्हि सः किमपि नैव जानाति, उचितम् अनुचितं वा नैव जानाति, तर्हि तदानीं किमपि कर्तुं पारयति, तर्हि तस्य अपराधित्वं भवितुमर्हति। अत एव अनुमानानि वस्तुतः प्रयोक्तव्यानि भवन्ति। अनुमानेषु तथा च कदाचित् एवमपि भवति, केचन तावत् तादृशाः अपि वाक्कीलाः भवन्ति येषाम् अयं समयः भवति यत् यया कयाचिद् रीत्या ते वादं जयन्तेव। तर्हि एतत् भवति वस्तुतः जल्पकथा भवति। तत्र जल्पे कथं विजयिनः भवन्ति, येन केन प्रकारेण ते विजयिनः भवन्ति। युक्ति सम्यक्तया असद्युक्तिरपि ते सद्युक्तिरिव प्रस्तुन्वन्ति। अतएव तत्र अनुमानस्य यः प्रयोगः भवति सः अनुमानप्रयोगः अवगन्तव्यः। हेत्वाभासानां प्रयोगः अवगन्तव्यः, हेतुहेत्वाभासविवेकः अवगन्तव्यः। पुनश्च जात्युत्तराणि अवगन्तव्यानि भवन्ति, पुनश्च निग्रहस्थानान्यपि अवगन्तव्यानि भवन्ति। किं निग्रहस्थानं? कदा स कश्चन पराजितः भविष्यति, कस्यां परिस्थितौ पराजितः भविष्यति, एतत् सर्वमपि तत्र निर्धारितमस्ति। अत एव वस्तुतः वादजल्पवितण्डा हेत्वाभास छलजाति निग्रहस्थानानां तत्त्वज्ञानान् निःश्रेयसाधिगमः इति यत् प्रोक्तं विद्यते तस्य विषये उद्योतकरेण प्रोक्तमस्ति। निःश्रेयसं तु यथा विद्यं वेदितव्यं निःश्रेयसं। तर्हि यथा यथा विद्या अस्ति तथा तथा तासु विद्यासु निःश्रेयसम् अवगन्तव्यं भवति। तर्हि एतेषां केवलं न्यायशास्त्रे एव मोक्षाधिगमार्थमेव प्रयोगः भवितुमर्हति इति न, अपि तु अन्यत्रापि निःश्रेयसप्राप्त्यर्थं, यथा विद्य निःश्रेयसप्राप्त्यर्थं लोके व्यापारेष्वपि पुनश्च न्यायशास्त्र न्यायालयेष्वपि तत्र विजयप्राप्त्यर्थमपि तस्य प्रयोगः भवितुमर्हति। अत एव गदाधर भट्टाचार्येण हेत्वाभास निरूपणावसरे एवं प्रोक्तमस्ति, हेत्वाभासास्तत्त्वनिर्णय विजय प्रयोजकत्वान् निरूप्यन्ते। हेत्वाभासास्तावत् निरूप्यन्ते कुतः? यतोहि ते तत्त्वनिर्णय प्रयोजकाः भवन्ति, पुनश्च ते विजय प्रयोजकाः। तर्हि न्यायालयेषु किमर्थं जनाः गच्छन्ति? तत्त्वनिर्णयार्थं जनाः गच्छन्ति। वस्तुतस्तु विजयार्थम् अपि गच्छन्ति। केचन तु एवं जानन्तः अपि तत्र गच्छन्ति न्यायालयेषु यत् यद्यपि इदं धनं मदीयं नास्ति, इयं भूमिः मदीया नास्ति, इदं भवनं मदीयं नास्ति, परन्तु तत्र न्यायालये अहं जेष्यामि इदं भवनं, जेष्यामि इमां भूमिं, एतत् जेष्यामि इदं धनम्, एतत् एवं विश्वासं विधाय केचन जनाः तत्र वादे प्रवर्तन्ते। अतएव वादः यदा प्रवृत्तः भवति, न्यायालयेषु यदा वादः प्रवृत्तः भवति, तत्र सम्यक्तया हेतुहेत्वाभासानां विवेकः करणीयः भवति। सः हेतुहेत्वाभासानां विवेकः यः कर्तुं पारयति वस्तुतः स एव सफलः भवति। तर्हि हेतुहेत्वाभासानां विवेकः एव वस्तुतः न्यायशास्त्रे सम्यक्तया क्रियते। पुनश्च कया रीत्या
स्वकीयस्य पक्षस्य समुपस्थापनं करणीयम्, कया रीत्या अन्य पक्षस्य निराकरणं कर्तव्यम्। यदि कश्चन हेत्वाभासान् प्रयुङ्क्ते तर्हि तेषु हेत्वाभासेषु असाधकता प्रदर्शनं करणीयम्। भवता यदनुमानं प्रयुक्तं तद् अनुमानं सम्यक् नास्ति। यतोहि पश्यतु, कदाचित् एवं भवति लोकेषु कश्चन जनः कयाचित् बालिकया वार्तां करोति, तर्हि तत्र एवं चिन्तितं भवति बहुधा अनेकैः जनैः यत् सः नरः स वा बालिका चरित्रहीनः। परन्तु एतादृशः यः निर्णयः अस्ति, सः निर्णयः कदाचित् वादेष्वपि न्यायालयेष्वपि एतादृशाः पक्षाः समुपस्थिताः भवन्ति। तर्हि एतादृशानां पक्षाणां परिहारः करणीयः। कया रीत्या परिहारः करणीयः भवति? तर्हि हेतुहेत्वाभास विवेकद्वारा। अत एव न्यायशास्त्रस्य, प्राचीन न्यायशास्त्रस्य या शैली विद्यते, तस्याः शैल्याः वादस्य या प्रवृत्तिः प्रक्रिया विद्यते, तस्याः प्रक्रियायाः कदाचित् तु तत्र वितण्डादीनाम् अपि प्रयोगः तत्र कृतः विद्यते। विजयार्थं तत्र कथं प्रयासः करणीयः, कदाचित् छलानामपि छलोत्तराण्यपि दीयन्ते। वादेषु न्यायालयेष्वपि कदाचित् छलप्रश्नाः भवन्ति, छलोत्तराणि कदाचित् प्रदीयन्ते, तर्हि तेषामपि परिज्ञानं करणीयं भवति। तर्हि यदि एतत् सर्वं परिज्ञातं स्यात् तर्हि न्यायशास्त्रस्य उपयोगः कर्तुं शक्यः, न्यायालयेषु आधुनिक न्यायप्रक्रियायामपि उपयोगः कर्तुं शक्यः। अत एव अद्य संक्षेपतः आधुनिक न्यायप्रक्रियायां कथं न्यायशास्त्रस्य उपयोगः स्यात् इति विषयम् अवलम्ब्य मया किमपि संक्षेपेण सारल्येन च मया प्रतिपादितम्। अत्र इदानीमेव अत्रैव अहं विरमामि। धन्यवादाः अवसरप्रदानाय। बहुशः धन्यवादाः प्रोफेसर सच्चिदानंद मिश्र महाभागाः। आपके व्याख्यान से सबसे जो बड़ी बात और परम आवश्यक बात ये निकल कर आई है कि आज जिस प्रकार से जो अपराधी हैं उनको निरपराधी, और जिन्होंने अपराध नहीं किया उनको किस तरह से एक वादी अपनी स्वेच्छा के अनुसार अपराधी घोषित कर देता है, सिद्ध कर देता है। उसका कारण क्या है कि न्याय दर्शन में जो अनुमान की प्रक्रिया बताई गई है, यदि उस अनुमान की प्रक्रिया के अनुसार यदि वो जानता नहीं है दूसरा, ये दो वादी हैं, एक वादी अपनी वाक चातुरी से एक व्यक्ति को जो अपराधी नहीं है उसको अपराधी सिद्ध कर रहा है, परंतु दूसरे व्यक्ति को यदि ये ज्ञान ही नहीं कि किस हेतु का, ये जिस हेतु का प्रयोग कर रहा है वो हेतु और साध्य जो सिद्ध करना चाहता है उनमें परस्पर व्याप्ति है या नहीं, संबंध है या नहीं, साहचर्य है या नहीं, और उदाहरण से वो सिद्ध नहीं कर पा रहा है। और इस बात की यदि वो जानता नहीं है, जो दूसरा जो निरपराधी सिद्ध करना चाहता है, यदि वो ये नहीं जानता है, तो मुझे लगता है कि आज जो स्थिति हमारी न्याय व्यवस्था की हो रही है कि किसी भी प्रकार से कोई भी निर्णय, जो वादी जो है, जो सशक्त वादी आपने भी कहा, जो बहुत अधिक शक्तिशाली है, वाक चतुर है, वो किसी भी प्रकार से निर्णय को अपने अनुसार बना सकता है, बदल सकता है। यदि न्याय दर्शन के इन पंचावयव वाक्यों का प्रयोग, हेतु सही क्या है और हेतुआभास किस प्रकार से है, कैसे कई बार हेतु दिखाई देता है कि ये सही है, इससे हम सिद्ध कर सकते हैं किसी भी अपराध को, कह लीजिए किसी को भी, तो उसकी यदि हमें पूरी जानकारी हो जाए, यदि न्याय दर्शन के इस अनुमान प्रक्रिया को हम सम्यक रूप से जान लेते हैं, सभी वादी जितने भी वकील हैं हमारे देश के, तो मुझे लगता है कि जो निश्रेयस सिद्धि के लिए ये षोडश जो पदार्थों में प्रमाण में जो अनुमान प्रमाण को भी कहा, तो मुझे लगता है कि ये निश्रेयस सिद्धि जो है ये हमारे देश के लिए, विश्व के लिए अत्यंत कल्याणकारी होगी। तो इन्हीं शब्दों के साथ मैं आपका पुनः पुनः धन्यवाद करती हूँ कि आपने हमें आधुनिक संदर्भ में न्याय दर्शन का उपयोग
किस प्रकार से लाभकारी है, ये आपने हमें हमारे सामने स्पष्ट किया। आपका बहुत बहुत धन्यवाद, हृदय से धन्यवाद। हमारे बीच डॉक्टर प्रोफेसर बलदेवानंद सागर जी हैं। बलदेवानंद सागर जी को तो सभी जानते हैं, आप एक महान पत्रकार हैं, आकाशवाणी के सबसे पहले प्रवक्ता हैं, समाचार वाचक हैं। एम आकाशवाणी से जैसे कहते हैं तो आपका नाम सबसे पहले सामने आता है। तो आपको मैं आमंत्रित करती हूँ कि धन्यवाद ज्ञापन आप कीजिए और इस कार्यक्रम को एक अंतिम रूप दीजिए। आप श्रोतव्य नहीं है सर। सर अनम्यूट कर लीजिए। भवन्तः हो श्रोतव्याः गया। न सन्ति। साम्प्रतं श्रूयते इति मन्ये। श्रूयते आम् श्रूयते। आम् इदानीं नमो श्रूयते। नमः। नमस्ते। श्रीमते आचार्याय सच्चिदानंद मूर्त्यात्मने सच्चिदानंद मिश्र महोदयाय बहुत बहुत धन्यवाद। मया सर्वमपि श्रुतं भगवन्, प्राञ्जलं प्रशस्तं सरलं च अभिभाषणम् आसीत् न्याय प्रक्रिया विषये। अपि च अहम् एकं श्लोकं स्मरन् आसम् तदा भवतः अभिभाषणं शृणुन् एव। यं शैवाः समुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बुद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः अर्हन् नित्यथ जैन शासनरताः कर्मेति मीमांसकाः सोऽयं नो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः। न्यायदर्शनम् अद्भुतं प्राचीनं नव्यम् इति अस्माकीना प्रशस्ता श्रेष्ठा नवीना च प्रणाली इति वक्तुं शक्यते। तत्र श्रीमद्भिः षोडश तत्त्वानि, षोडश प्रमाणानि, षोडश हेतुनीति अत्र प्रतिपादितानि। मध्ये मध्ये अनेकेषां विदुषां सन्दर्भः अपि प्रदत्तः। मार्कण्डेय काटजू महाभागानां तत्र सन्दर्भः प्रदत्तः। मार्कण्डेय काटजू महाभागैः लिखितः आलेखः तत्र अन्तर्जाले वर्तते। भवन्तः जानन्ति इति मन्ये, भवन्तः सर्वेपि संस्कृतानुरागिणः। तत्र तैः उक्तं यत् संस्कृत भाषा केवलं कर्मकाण्डस्य भाषा नास्ति, एषा अस्ति वैज्ञानिका भाषा। तस्य आलेखस्य शीर्षकम् अस्ति साइंसेज इन संस्कृत। हिंदी भाषायाम् आंग्ल भाषायाम् अपि वर्तते। अतएव न्यायदर्शनेन वयं यत्किमपि सत्यान्वेषणं कर्तुं, तथ्यान्वेषणं प्रतिष्ठापयितुं प्रयतामहे तत् कर्तुं शक्यते इति भवद्भिः सरलया भाषया शैल्या च प्रमाणीकृतं। तदर्थम् अनेकशः धन्यवादाः। संस्कृत अकादमी का यह कार्यक्रम संस्कृत नवोन्मेष अद्भुत है। उपाध्यक्षा माननीय प्रोफेसर कांता भाटिया जी की उपाध्यक्ष में और हमारे डॉक्टर अरुण कुमार झा जी है, उनके सचिवत्व में ये जो नई हमारी एक प्रकार से व्याख्यान प्रणाली, व्याख्यान माला आरंभ हुई है, इससे सुबहु उपकृतम इति वक्तुम शक्यते। पिछली बार गिरीशनाथ झा जी को हम सुन रहे थे, जिन्होंने कंप्यूटेशनल लिंग्विस्टिक और संस्कृत के बारे में बहुत ही सहज सरल व्याख्यान दिया। इसी प्रकार डॉक्टर राधा वल्लभ त्रिपाठी जी ने बहुत अपनी ओर से विषय का प्रतिपादन किया। तो आप जैसे विद्वान आकर संस्कृत अकादमी दिल्ली के लिए जो अपना समय निकालकर व्याख्यान देकर संस्कृत अनुरागी, हम सब जो भारतीय दर्शन अनुरागी हैं और हमारा जो हम कहेंगे जो तत्व चिंतन है उसके बारे में अपना अपना अनुभव और अपना चिंतन रखते हैं, उसके लिए आपका बहुत बहुत धन्यवाद। और संस्कृत अकादमी की जो पूरी टीम है कार्यकारिणी के साथ, कांता मैडम जी, ये इसी तरह की परंपरा, और अब कोरोना काल प्रायः पूरा हो रहा है तो हम प्रत्यक्ष से मिलके प्रत्यक्ष आपको सुने। प्रातिभाषिक संगोष्ठी तो ठीक है, ये तो है ही है, दर्शन का विषय है, लेकिन साक्षात सुनेंगे तो और आनंद आएगा। आप सबको बहुत बहुत धन्यवाद और इस कार्य के लिए मुझे अवसर दिया उसके लिए भी आपको धन्यवाद। जयतु भारतम, जयतु संस्कृत। धन्यवाद प्रोफेसर बलदेवानंद सागर जी, आपने इतने सुमधुर स्वर में धन्यवाद ज्ञापन दिया। अब मैं शांति पाठ के लिए आमंत्रित करती हूँ श्री मनोज डीमरी जी को। पुनः मिलेंगे
और हम चाहेंगे कि सब स्वस्थ रहें ताकि हम पुनः प्रत्यक्ष रूप में मिलें और अन्य कार्यक्रमों का भी आनंद लें। तो डिमरी जी शांति पाठ करें। हरि ओम माथ्यो शांतिरंतरिक्षं शांति पृथ्वी शांतिरापा शांतिरोखदयाः शांतिः वनस्पतयः शांतिर्विश्वे देवा शांति ब्रह्म शांति सर्वगुण शांतिः शांतिरेव शांति सामा शांतिरेधि। ओम सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति सुशांतिर्भवतु। अंत में मैं दिल्ली संस्कृत अकादमी के सचिव महोदय, जिनकी प्रेरणा और अथक प्रयास से ये सारी टीम कार्य कर रही है, और दिल्ली सरकार के हमारे उप मुख्यमंत्री, हमारे शिक्षा मंत्री, जो हमें समय समय पर इस प्रकार के नवोन्मेष के कार्यक्रम करने के लिए प्रेरित करते हैं, उनका पुनः पुनः धन्यवाद करती हूँ और आशा करती हूँ कि हम पुनः इस प्रकार के कार्यक्रमों के साथ मिलेंगे। धन्यवाद। नमस्ते। नमस्ते।